श्री गणेशाय नमः अस्य श्री राम रक्षा स्तोत्र मंत्र बुध श्री सीता देवता अनुष्टुप छंद सीता शक्ति श्रीमद हनुमान कीलकम श्री, की श्री राम चंद्र प्रीत्यर्थे राम रक्षा स्तोत्र जपे विनियोग अथ ध्यानम् ध्यान धृत शरधनुषम बद्धपद्मासनस्थं पीतं वासो वसानवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीतामुखकमलनिलल्लोचनलङ्कारदीप्तं ददतमुरुजटामण्डनं रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं -एक पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामम् रामं राजीवलोचनं जानकी लक्ष्मणोपेतै जटाङ्कुटमण्डितम् सासितूढधनुर्बाण पाणिन्दरान्तकं स्वलीलया जगत्रातुम् आविर्भूतमजं विभुम् राम रक्षां पठेत् प्राज्ञः शिरो मे राघव वह पातु भालंद शरथात मजहा काऊसल्ले ओद्रश उपातु विश्वा मित्रह प्रिय श्रुति ग्रहादं पातु मखत्राता मुखम साऊ मित्रिवस सलहा जीवाओं विद्याविधि पातु कंठम भरतवंदिता स्कंदाओं दिव्यायुध पातु भुजाओं भगने शकार मुकहा करोसी तापतिपातु रुधये इंजाम मध्यम् पातु खरध्वंसि नाभिमत्प्रभु ऊरूरवत्तमः पातु रक्षः विनाशकृत् जानुनीसेतुकृत् पातु जङ्घे दशमुखान्तकः पादौ विभीषणश्रीतः पातु, पातु रामोऽखिलं वपुः एतां रामबलोकेतां रक्षाम्यः सुकृति पठेत् सचिराय सुखी पुत्री विजयी विनयी भवेत। पाताल भूतल व्योम चारिणस्चद्म चारिणः नद्रष्टु पपिशक्तास्ते रक्षितं राम नाम भी रामेति राम भद्रेति राम चंद्रेति वास्मरन नरो नलिप्यते पापईर भुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्ना अभिरक्षितम्

विरामस्तकलापदाम् अभिरामस्त्रिलोकानां रामश्रीमान्सनप्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ फलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानाम् श्रेष्ठौ सर्वधनुष्मताम् रक्षः कुलनिहन्तारौ त्राये तान्नौ रमौ धनुषा विशस्पृशा वक्षया शुभनिषङ्गिनौ रक्षणाय मम रामलक्ष्मणा वग्रताः पथि सदैव गच्छतां सन्नद्धः कवची खड्गी चाप बाणधरो युवा गच्छन्मनोरथोऽस्माकम् रामः पातु स लक्ष्मणः रामो शुरो ता शरथीशुरो लक्ष्मणानुचरो बलि काकुस्थः पुरुषः पूर्णः कौसल्ययो रघुत्तमः वेदान्तवेद्यो यज्ञैशः पुराणपुरुषोत्तमः जानकीवल्लभ श्रीमान्नप्रमेयपराक्रमः इत्येतादिजपे नित्यम् मद्भक्तः श्रद्धयान्वितः अश्वमेधादिकम् पुण्यम् सम्प्राप्नोति न संशयः रामं ्यामं पद्माक्षं पीतवाससं स्तुवन्ति नाम संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुस्थं करुणानवं गुणनिधिं विप्रियं धार्मिकं राजेन्द्रं दशरथतनयं शामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकम् राघव रावणारीमायद्रा राम रामचंद्रा मेधसे नाथाय ना सीताया पतए नम श्री राम रघुनंदन राम, राम, राम श्री राम भरताग्रज राम श्रीराम भरता रामकर्कश राम राम, श्री राम, राम, राम श्रीराम शरणं भव राम राम, राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृहामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत पिता रामचंद्र स्वामी रामो मत सखा रामचंद्र सर्वस्व मे रामचंद्रो दयालु नान्यंजाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तुजनकात्मजा पुरतो मारुतिर्यस्य तं वंदे रघुनंदनम् लोकाभिरामं रणरंगधीरम् राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगै चितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वा नरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये

रामो राजमणिस्तदा विजयते रामं रमेशं भजे रामेणाभियतान्निशाचरचमु रामाय तस्मै नमः रामान्नास्ति परायणम् परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयस्तदा भवतु मे भो मा राम मामुद्धरव रामे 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 रामे। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने इति श्रीबुधकौशिकविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु